श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। षष्ठः सर्गः रावणगृहावेक्षणम् सनिकामं विमानेषु विषण्ण कामरूपधृत् सनिकामं विमानेषु विषण्ण कामरूपधृत् विचचार पुनर्लङ्काम् लाघवेन समन्वितः विचचार पुनर्लङ्काम् लाघवेन समन्वितः सनिकामं विमानेषु विषण्ण कामरूपधृत् विचचार पुनर्लङ्काम् लाघवेन समन्वितः आससादाथ लक्ष्मीवान् राक्षसेन्द्र निवेशनम् आससादाथ लक्ष्मीवान् राक्षसेन्द्र निवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् आससादात लक्ष्मीवान् राक्षसेन्द्र निवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनम् रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनम् समीक्षमाणो भवनम् चकाशे कपिकुञ्जरः समीक्षमाणो भवनम् चकाशे कपिकुञ्जरः रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनम् समीक्षमाणो भवनम् चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिः द्वारैश्च रुचिरैर्वृतम् विचित्राभिश्च कक्ष्याभिः द्वारैश्च रुचिरैर्वृतम् रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिः द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितम् असंहार्यैः हयैस्यन्दनयायिभिः उपस्थितम् असंहार्यैः हयैस्यन्दनयायिभिः गजास्मितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितम् असंहारैः हयैः चन्दनयायिभिः सिंह
सिंहव्याघ्रतनुत्राणैः सिंहव्याघ्रतनुत्राणैः दान्तकाञ्चनराजतैः दान्तकाञ्चनराजतैः सिंहव्याघ्रतनुत्राणैः सिंहव्याघ्रतनुत्राणैः दान्तकाञ्चनराजतैः दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः सदा विचरितं रथैः घोषवद्भिर्विचित्रैश्च घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः सदा विचरितं रथैः सिंहव्याघ्रतनुत्राणैः दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं बहुरत्नसमाकीर्णं पराध्यासनभाजनं पराध्यासनभाजनं बहुरत्नसमाकीर्णं बहुरत्नसमाकीर्णं पराध्यासनभाजनं पराध्यासनभाजनं महारथसमावासं महारथसमावासं महारथमहास्वनं महारथमहास्वनं महारथसमावासं महारथसमावासं महारथमहास्वनं महारथमहास्वनं महारथसमावासं महारथसमावासं महारथमहास्वनं महारथमहास्वनं बहुरत्नसमाकीर्णं पराध्यासनभाजनं महारथसमावासं महारथमहास्वनं दृश्यैश्च परमोदारैः दृश्यैश्च परमोदारैः तैस्तैश्च मृगपक्षिभिः तैस्तैश्च मृगपक्षिभिः दृश्यैश्च परमोदारैः दृश्यैश्च परमोदारैः तैस्तैश्च मृगपक्षिभिः तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः परिपूर्णं समन्ततः विविधैर्बहुसाहस्रैः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः परिपूर्णं समन्ततः दृश्यैश्च परमोदारैः तैस्रैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् रक्षोभिश्च सुरक्षितम् विनीतैरन्तपालैश्च विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् रक्षोभिश्च सुरक्षितम् मुख्याभिश्च वरस्त्रीभिः मुख्याभिश्च परस्त्रीभिः परिपूर्णं समन्ततः परिपूर्णं समन्ततः मुख्याभिश्च वरस्त्रीभिः मुख्याभिश्च परस्त्रीभिः परिपूर्णं समन्ततः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नम् मुदितप्रमदारत्नम् राक्षसेन्द्रनिवेशनम् राक्षसेन्द्रनिवेशनम् मुदितप्रमदारत्नम् मुदितप्रमदारत्नम् राक्षसेन्द्रनिवेशनम् राक्षसेन्द्रनिवेशनम् वराभरणसंह्लादैः वराभरणसंह्लादैः समुद्रस्वननिस्वनम् समुद्रस्वननिस्वनम् वराभरणसंह्लादैः वराभरणसंह्लादैः समुद्रस्वननिस्वनम् समुद्रस्वननिस्वनम् मुदितप्रमदारत्नम् राक्षसेन्द्रनिवेशनम् वराभरणसंह्लादैः समुद्रस्वननिस्वनम् तद्राजगुणसम्पन्नम् तद्राजगुणसम्पन्नम् मुख्यैश्च वरचन्दनैः मुख्यैश्च वरचन्दनैः
तद्राजगुणसम्पन्नम् तद्राजगुणसम्पन्नम् मुख्यैश्च वरचन्दनैः मुख्यैश्च वरचन्दनैः महाजनैः समाकीर्णम् महाजनैः समाकीर्णम् सिंहैरिव महद्वनम् सिंहैरिव महद्वनम् महाजनैः समाकीर्णम् महाजनैः समाकीर्णम् सिंहैरिव महद्वनम् सिंहैरिव महद्वनम् तद्राजगुणसम्पन्नम् मुख्यैश्च वरचन्दनैः महाजनैः समाकीर्णम् सिंहैरिव महद्वनम् भेरी मृदङ्गाभिरुतम् भेरी मृदङ्गाभिरुतम् शङ्खघोषविनादितम् शङ्खघोषविनादितम् भेरी मृदङ्गाभिरुतम् भेरी मृदङ्गाभिरुतम् शङ्खघोषविनादितम् शङ्खघोषविनादितम् नित्यार्चितम् पर्वहुतम् नित्यार्चितम् पर्वहुतम् पूजितम् राक्षसैः सदा पूजितम् राक्षसैः सदा नित्यार्चितम् पर्वहुतम् नित्यार्चितम् पर्वहुतम् पूजितम् राक्षसैः सदा पूजितम् राक्षसैः सदा भेरी मृदङ्गाभिरुतम् शङ्खघोषविनादितम् नित्यार्चितम् पर्वहुतम् पूजितम् राक्षसैः सदा समुद्रमिव गम्भीरम् समुद्रमिव गम्भीरम् समुद्रमिव निस्वनम् समुद्रमिव निस्वनम् समुद्रमिव गम्भीरम् समुद्रमिव गम्भीरम् समुद्रमिव निस्वनम् समुद्रमिव निस्वनम् महात्मनो महद्वेष्म महात्मनो महद्वेष्म महारत्नपरिच्छदम् महारत्नपरिच्छदम् महात्मनो महद्वेष्म महात्मनो महद्वेष्म महारत्नपरिच्छदम् महारत्नपरिच्छदम् समुद्रमिव गम्भीरम् समुद्रमिव निस्वनम् महात्मनो महद्वेष्म महारत्नपरिच्छदम् महारत्नसमाकीर्णम् महारत्नसमाकीर्णम् ददर्श स महाकपिः ददर्श स महाकपिः महारत्नसमाकीर्णम् महारत्नसमाकीर्णम् ददर्श स महाकपिः ददर्श स महाकपिः विराजमानम् वपुषा विराजमानम् वपुषा गजाश्वरथसङ्कुलम् गजाश्वरथसङ्कुलम् विराजमानम् वपुषा विराजमानम् वपुषा गजाश्वरथसङ्कुलम् गजाश्वरथसङ्कुलम् महारत्नसमाकीर्णम् ददर्श स महाकपिः विराजमानम् वपुषा गजाश्वरथसङ्कुलम् लङ्काभरणमित्येव लङ्काभरणमित्येव सोमन्यत महाकपिः सोमन्यत महाकपिः लङ्काभरणमित्येव लङ्काभरणमित्येव सोमन्यत महाकपिः सोमन्यत महाकपिः चचार हनुमांस्तत्र चचार हनुमांस्तत्र रावणस्य समीपतः रावणस्य समीपतः चचार हनुमांस्तत्र चचार हनुमांस्तत्र रावणस्य समीपतः रावणस्य समीपतः लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः।